श्री गुरुभ्यो नमः। हरिः ओम्। ॐ श्रीगुरुभ्यो नमः। हरिः ओम्। प्रजापतिरश्वमेधमसृजत। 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 सोऽस्मात् सृष्टोपा आक्रामत्। सोऽस्मात् सृष्टोपा आक्रामत्। सोऽस्मात् सृष्टोपा आक्रामत्। तमष्टादशिभिरनुप्रायुङ्क्त। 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 तमा आप्नोत्। तमा आप्नोत्। तमा आप्नोत्। तमाप्त्वाष्टादशिभिरवारुन्ध। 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 यदष्टादशिन आलभ्यन्ते। यदष्टादशिना लभ्यन्ते। यदष्टादशिना लभ्यन्ते। यज्ञमेव तैराप्त्वा यजमानो वरुन्धे। यज्ञमेव तैराप्त्वा यजमानो वरुन्धे। यज्ञमेव तैराप्त्वा यजमानो वरुन्धे। संवत्सरस्य वा एषा प्रतिमा। संवत्सरस्य वा एषा प्रतिमा। संवत्सरस्य वा एषा प्रतिमा। यदष्टादशिनः। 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 द्वादशमासाः पञ्चर्तवः। द्वादशमासाः पञ्चर्तवः। द्वादशमासाः पञ्चर्तवः। संवत्सरोऽष्टादशः। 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 यदष्टादशिन आलभ्यन्ते। यदष्टादशिना लभ्यन्ते। यदष्टादशिना लभ्यन्ते। संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे। संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे। संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे। अग्निष्टे एन्यान् पशूनुपाकरोति। अग्निष्टे एन्यान् पशूनुपाकरोति। अग्निष्टे एन्यान् पशूनुपाकरोति। इतरेषु यूपे एष्वष्टादशिनो जामित्वाय। इतरेषु यूपे एष्वष्टादशिनो जामित्वाय। इतरेषु यूपे एष्वष्टादशिनो जामित्वाय। नवनवा लभ्यन्ते सवीर्यत्वाय। नवनवा लभ्यन्ते सवीर्यत्वाय। नवनवा लभ्यन्ते सवीर्यत्वाय। यदारण्यैः सर्गस्थापयेत्। यदारण्यैः सर्गस्थापयेत्। यदारण्यैः सर्गस्थापयेत्। व्यवस्येतां पिता पुत्रौ। व्यवस्येतां पिता पुत्रौ। व्यवस्येतां पिता पुत्रौ। व्यध्वानः क्रामेयुः। व्यध्वानः क्रामेयुः। व्यध्वानः क्रामेयुः। विदूरं ग्रामयोर्ग्रामान्तौ स्याताम्। विदूरं ग्रामयोर्ग्रामान्तौ स्याताम्। विदूरं ग्रामयोर्ग्रामान्तौ स्याताम्। ऋक्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायेरन्। ऋक्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायेरन्। ऋक्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायेरन्। तदाहुः अपशवो वा एते। अपशवो वा एते। अपशवो वा एते। यदारण्याः। यदारण्यैः सर्गस्थापयेत्। यदारण्यैः सर्गस्थापयेत्। यदारण्यैः सर्गस्थापयेत्। क्षिप्रे यजमानमरण्यं मृतगं हरेयुः। क्षिप्रे यजमानमरण्यं मृतगुं हरेयुः। क्षिप्रे यजमानमरण्यं मृतगुं हरेयुः। अरण्यायतना ह्यारण्याः पशव इति। अरण्यायतना ह्यारण्याः पशव इति। अरण्यायतना ह्यारण्याः पशव इति। यत्पशून्नालभेत। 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 अनवरुद्धा अस्य पशवः स्युः। अनवरुद्धा अस्य पशवः स्युः। अनवरुद्धा अस्य पशवः स्युः। यत्पर्यग्निकृतानुत्सृजेत्। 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 यज्ञवेषसं कुर्यात्। यज्ञवेषसं कुर्यात्। यज्ञवेषसं कुर्यात्। यत्पशूनालभते। पशूनालभते। पशूनालभते। तेनैव पशूनवरुन्धे। तेनैव पशूनवरुन्धे। तेनैव पशूनवरुन्धे। यत्पर्यग्निकृतानुत्सृजत्य यज्ञवेषसाय। पर्यग्निकृतानुत्सृजत्य यज्ञवेषसाय। यत्पर्यग्निकृतानुत्सृजत्य यत्पर्यग्निकृतानुत्सृजत्य यज्ञवेषसाय। अवरुद्धा अस्य पशवो भवन्ति। अवरुद्धास्य पशवो भवन्ति। अवरुद्धास्य पशवो भवन्ति। न यज्ञवेषसं भवति। न यज्ञवेषसं भवति। न यज्ञवेषसं भवति। नेजमानमरण्यं मृतगं हरन्ति। नेजमानमरण्यं मृतगं हरन्ति। नेजमानमरण्यं मृतगं हरन्ति। ग्राम्यैः सर्गस्थापयति। ग्राम्यैः सर्गस्थापयति। ग्राम्यैः सर्गस्थापयति। एते वै पशवः क्षेमो नाम। एते वै पशवः क्षेमो नाम। एते वै पशवः क्षेमो नाम। संपिता पुत्राववस्यतः। संपिता पुत्राववस्यतः। संपिता पुत्राववस्यतः। समध्वानः क्रामन्ति। समध्वानः क्रामन्ति। समध्वानः क्रामन्ति। समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः। समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः। समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः। नक्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायन्ते। नर्क्षीकाः पुरुषव्याघ्राः परिमोषिणः व्याधिनीस्तस्करा अरण्येष्वाजायन्ते। नर्क्षीकाः पुरुषव्याघ्राः परिमोषिणः व्याधिनीस्तस्करा अरण्येष्वाजायन्ते। ऋतवस्यातामुत्सृजेत्स्त्रयस्त्रीणि च। ऋतवस्यातामुत्सृजेत्स्यतस्त्रीणि च। ऋतवस्यातामुत्सृजेत्स्यतस्त्रीणि च। प्रजापतिर्कामयतोभौ लोकाववरुन्धीयेत्। प्रजापतिरकामयतोभौ लोकाववरुन्धीयेति। प्रजापतिरकामयतोभौ लोकाववरुन्धीयेति। प्रजापतिरकामयतोभौ लोकाववरुन्धीयेति। स एतानुभयान् पशूनपश्यत्। स एतानुभयान् पशूनपश्यत्। स एतानुभयान् पशूनपश्यत्। ग्राम्यागश्चारण्यागश्च। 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 तानालभत। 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 तैर्वै सौभौ लोकाववरुन्ध। तैर्वै उभौ लोकाववारुन्ध। तैर्वै उभौ लोकाववारुन्ध। ग्राम्यैरेव पशुभिरिमल्लोकमवारुन्ध। ग्राम्यैरेव पशुभिरिमल्लोकमवारुन्ध। ग्राम्यैरेव पशुभिरिमल्लोकमवारुन्ध। आरण्यैरमुम्। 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 यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। यदारण्यान्। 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 अमुन्तैः। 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 अनवरुद्धो वा एतस्य संवत्सर इत्याहुः। अनवरुद्धो वा एतस्य संवत्सर इत्याहुः। अनवरुद्धो वा एतस्य संवत्सर इत्याहुः। य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति। य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति। य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति। एतावान् वै संवत्सरः। एतावान् वै संवत्सरः। एतावान् वै संवत्सरः। यच्चातुर्मास्यानि। यच्चातुर्मास्यानि यदेते चातुर्मास्याः पशव आलभ्यन्ते। एते चातुर्मास्याः पशवा लभ्यन्ते। एते चातुर्मास्याः पशवा लभ्यन्ते। प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे। प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे। प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे। विवा एष प्रजया पशुभिर्ऋध्यते। विवा एष प्रजया पशुभिर्ऋध्यते। विवा एष प्रजया पशुभिर्ऋध्यते। यः संवत्सरं प्रयुङ्क्ते। यः संवत्सरं प्रयुङ्क्ते। यः संवत्सरं प्रयुङ्क्ते। संवत्सरः सुवर्गो लोकः। संवत्सरः सुवर्गो लोकः। संवत्सरः सुवर्गो लोकः। सुवर्गं तु लोकं नापराध्नोति। सुवर्गं तु लोकं नापराध्नोति। सुवर्गं तु लोकं नापराध्नोति। प्रजा वै पशव एकादशिनी। प्रजा वै पशव एकादशिनी। प्रजा वै पशव एकादशिनी। यदेत ऐकादशिनाः पशव आलभ्यन्ते। यदेत ऐकादशिनाः पशव आलभ्यन्ते। यदेत ऐकादशिनाः पशव आलभ्यन्ते। साक्षादेव प्रजां पशून् यजमानो वरुन्धे। साक्षादेव प्रजां पशून् यजमानो वरुन्धे। साक्षादेव प्रजां पशून् यजमानो वरुन्धे। प्रजापतिर्विराजमसृजत। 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 सा सृष्टाश्वमेधं प्राविशत्। सा सृष्टाश्वमेधं प्राविशत्। प्राविशत्। सा सृष्टाश्वमेधं प्राविशत्। तान् दशिभिरनुप्रायुङ्क्त। तान् दशिभिरनुप्रायुङ्क्त। तान् दशिभिरनुप्रायुङ्क्त। तामाप्नोत्। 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 तामाप्त्वा दशिभिरवारुन्धा। तामाप्त्वा दशिभिरवारुन्धा। तामाप्त्वा दशिभिरवारुन्धा। यद्दशिन आलभ्यन्ते। दशिना लभ्यन्ते। यद्दशिना लभ्यन्ते। विराजमेव तैराप्त्वा यजमानो वरुन्धे। विराजमेव तैराप्त्वा यजमानो वरुन्धे। विराजमेव तैराप्त्वा यजमानो वरुन्धे। एकादशदशत आलभ्यन्ते। एकादशदशत आलभ्यन्ते। एकादशदशत आलभ्यन्ते। एकादशाक्षरा त्रिष्टुप्। एकादशाक्षरा त्रिष्टुप्। एकादशाक्षरा त्रिष्टुप्। त्रैष्टुभाः पशवः। त्रैष्टुभाः पशवः। त्रैष्टुभाः पशवः। पशूनेवावरुन्धे। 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 वैश्वदेवो वा अश्वः। वैश्वदेवो वा अश्वः। वैश्वदेवो वा अश्वः। नानादेवत्याः पशवो भवन्ति। नानादेवत्याः पशवो भवन्ति। नानादेवत्याः पशवो भवन्ति। अश्वस्य सर्वत्वाय। अश्वस्य सर्वत्वाय। अश्वस्य सर्वत्वाय। अश्वस्य सर्वत्वाय। नानारूपा भवन्ति। नानारूपा भवन्ति। नानारूपा भवन्ति। तस्मान्नानारूपाः पशवः। तस्मान्नानारूपाः पशवः। तस्मान्नानारूपाः पशवः। बहुरूपा भवन्ति। बहुरूपा भवन्ति। बहुरूपा भवन्ति। तस्माद् बहुरूपाः पशवः समृद्ध्यै। तस्मात् बहुरूपाः पशवः समृद्ध्यै। तस्मात् बहुरूपाः पशवः समृद्ध्यै। आरण्यान् लोको दशिन आलभ्यन्ते नानारूपाः पशवो द्वे च। आरण्यान् लोको दशिना लभ्यन्ते नानारूपाः पशवो द्वे च। आरण्यान् लोको दशिना लभ्यन्ते नानारूपाः पशवो द्वे च। अस्मै वै लोकाय ग्राम्याः पशव आलभ्यन्ते। अस्मै वै लोकाय ग्राम्याः पशव आलभ्यन्ते। अस्मै वै लोकाय ग्राम्याः पशव आलभ्यन्ते। अमुष्मा आरण्याः। अमुष्मा आरण्याः। अमुष्मा आरण्याः। यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। इदारण्यान्। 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 अमुन्तैः। अमुन्तैः। मुक्तैः। उभयान् पशूना लभते। उभयान् पशूना लभते। उभयान् पशूना लभते। ग्राम्यागश्चारण्यागश्च। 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 उभयोर्लोकयोरवरुध्यै। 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 उभयान् पशूना लभते। उभयान् पशूना लभते। उभयान् पशूना लभते। ग्राम्यागश्चारण्यागश्च। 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 उभयस्यान्नाद्यस्यावरुध्यै। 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 उभयान् पशूना लभते। उभयान् पशूना लभते। उभयान् पशूना लभते। ग्राम्यागश्चारण्यागश्च। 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 उभयेषां पशूनामवरुध्यै। उभयेषां पशूनामवरुध्यै। उभयेषां पशूनामवरुध्यै। त्रयस्त्रयो भवन्ति। त्रयस्त्रयो भवन्ति। त्रयस्त्रयो भवन्ति। त्रय इमे लोकाः। त्रय इमे लोकाः। त्रय इमे लोकाः। एषां लोकानामाप्त्यै। एषां लोकानामाप्त्यै। एषां लोकानामाप्त्यै। ब्रह्मवादिनो वदन्ति। ब्रह्मवादिनो वदन्ति। ब्रह्मवादिनो वदन्ति। कस्मात् सत्यात्। कस्मात् सत्यात्। कस्मात् सत्यात्। अस्मिन् लोके बहवः कामा इति। अस्मिन् लोके बहवः कामा इति। अस्मिन् लोके बहवः कामा इति। यत्समानेभ्यो देवताभ्योऽन्ये पशव आलभ्यन्ते। यत्समानेभ्यो देवताभ्योऽन्ये पशव आलभ्यन्ते। यत्समानेभ्यो देवताभ्योऽन्ये पशव आलभ्यन्ते। अस्मिन्नेव तल्लोके कामान् दधाति। अस्मिन्नेव तल्लोके कामान् दधाति। अस्मिन्नेव तल्लोके कामान् दधाति। तस्मादस्मिन् लोके बहवः कामाः। तस्मादस्मिन् लोके बहवः कामाः। तस्मादस्मिन् लोके बहवः कामाः। त्रयाणां त्रयाणागं सह वपा जुहोति। त्रयाणां त्रयाणागं सह वपा जुहोति। त्रयाणां त्रयाणागं सह वपा जुहोति। त्र्यावृतो वै देवाः। त्र्यावृतो वै देवाः। त्र्यावृतो वै देवाः। त्र्यावृत इमे लोकाः। त्र्यावृत इमे लोकाः। त्र्यावृत इमे लोकाः। एषां लोकानामाप्त्यै। एषां लोकानामाप्त्यै। एषां लोकानामाप्त्यै। एषां लोकानां क्लृप्त्यै। एषां लोकानां क्लृप्त्यै। एषां लोकानां क्लृप्त्यै। पर्यग्निकृतानारण्यानुत्सृजन्त्यहिगंसायै। पर्यग्निकृतानारण्यानुत्सृजन्त्यहिगुंसायै। पर्यग्निकृतानारण्यानुत्सृजन्त्यहिगुंसायै। अवरुध्या उभयान् पशूना लभते सत्यादहिगुंसायै। अवरुध्या उभयान् पशूना लभते सत्यादहिगुंसायै। अवरुध्या उभयान् पशूना लभते सत्यादहिगुंसायै। युञ्जन्ति प्रथममित्याह। युञ्जन्ति प्रथममित्याह। युञ्जन्ति प्रथममित्याह। असौ वा आदित्यो प्रथ्नः। असौ वा आदित्यो प्रथ्नः। असौ वा आदित्यो प्रथ्नः। आदित्यमेवास्मै युनक्ति। आदित्यमेवास्मै युनक्ति। आदित्यमेवास्मै युनक्ति। अरुषमित्याह। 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 अग्निर्वा अरुषः। अग्निर्वा अरुषः। अग्निर्वा अरुषः। अग्निमेवास्मै युनक्ति। अग्निमेवास्मै युनक्ति। अग्निमेवास्मै युनक्ति। चरन्तमित्याह। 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 वायुर्वै चरन्। वायुर्वै चरन्। वायुर्वै चरन्। वायुमेवास्मै युनक्ति। वायुमेवास्मै युनक्ति। वायुमेवास्मै युनक्ति। परितस्थुष इत्याह। परितस्थुष इत्याह। परितस्थुष इत्याह। इमे वै लोकाः परितस्थुषः। इमे वै लोकाः परितस्थुषः। इमे वै लोकाः परितस्थुषः। इमानेवास्मै लोकान् युनक्ति। इमानेवास्मै लोकान् युनक्ति। इमानेवास्मै लोकान् युनक्ति। रोचन्ते रोचनादिवीत्याह। रोचन्ते रोचनादिवीत्याह। रोचन्ते रोचनादिवीत्याह। नक्षत्राणि वै रोचनादिवी। नक्षत्राणि वै रोचनादिवी। नक्षत्राणि वै रोचनादिवी। नक्षत्राण्येवास्मै रोचयति। नक्षत्राण्येवास्मै रोचयति। नक्षत्राण्येवास्मै रोचयति। युञ्जन्त्यस्य काम्येत्याह। युञ्जन्त्यस्य कामेत्याह। युञ्जन्त्यस्य कामेत्याह। युञ्जन्त्यस्य काम्येत्याह। युञ्जन्त्यस्य काम्येत्याह। युञ्जन्त्यस्य काम्येत्याह। कामानेवास्मै युनक्ति। कामानेवास्मै युनक्ति। कामानेवास्मै युनक्ति। हरिविपक्षसेत्याह। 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 इमे वै हरिविपक्षसा। इमे वै हरिविपक्षसा। इमे वै हरिविपक्षसा। इमे एवास्मै युनक्ति। इमे एवास्मै युनक्ति। इमे एवास्मै युनक्ति। शोणाधृष्णो नृवाहसेत्याह। शोणाधृष्णो नृवाहसेत्याह। शोणाधृष्णो नृवाहसेत्याह। अहोरात्रे वै नृवाहसा। अहोरात्रे वै नृवाहसा। अहोरात्रे वै नृवाहसा। अहोरात्रे एवास्मै युनक्ति। अहोरात्रे एवास्मै युनक्ति। अहोरात्रे एवास्मै युनक्ति। एता एवास्मै देवता युनक्ति। एता एवास्मै देवता युनक्ति। एता एवास्मै देवता युनक्ति। स्वर्गस्य लोकस्य समष्ट्यै। स्वर्गस्य लोकस्य समष्ट्यै। स्वर्गस्य लोकस्य समष्ट्यै। केतुं कृण्वन्न केतव इति ध्वजं प्रतिमुञ्चति। केतुं कृण्वन्न केतव इति ध्वजं प्रतिमुञ्चति। केतुं कृण्वन्न केतव इति ध्वजं प्रतिमुञ्चति। यश एवैनकं राज्ञा आङ्गमयति। यश एवैनकं राज्ञा आङ्गमयति। यश एवैनकं राज्ञा आङ्गमयति। जीमूतस्येव भवति प्रतीकमित्याह। जीमूतस्येव भवति प्रतीकमित्याह। जीमूतस्येव भवति प्रतीकमित्याह। यथा यजुरेवैतत्। यथा यजुरेवैतत्। यथा यजुरेवैतत्। ये ते पन्थानः सवितः पूर्व्यास इत्यध्वर्युर्यजमानं वाचयत्यभिजित्यै। ये ते पन्थानः सवितः पूर्व्यास इत्यध्वर्युर्यजमानं वाचयत्यभिजित्यै। ये ते पन्थानः सवितः पूर्व्यास इत्यध्वर्युर्यजमानं वाचयत्यभिजित्यै। परा वा एतस्य यज्ञ एति। परा वा एतस्य यज्ञ एति। परा वा एतस्य यज्ञ एति। यस्य पशुरुपाकृतोऽन्यत्र वेद्या एति। यस्य पशुरुपाकृतोऽन्यत्र वेद्या एति। यस्य पशुरुपाकृतोऽन्यत्र वेद्या एति। एतग्स्तोतरेतेन पथा पुनरश्वमावर्तयासि न इत्याह। एतग्स्तोतरेतेन पथा पुनरश्वमावर्तयासि न इत्याह। एतग्स्तोतरेतेन पथा पुनरश्वमावर्तयासि न इत्याह। वायुर्वै स्तोता। वायुर्वै स्तोता। वायुर्वै स्तोता। वायुमेवास्य परस्ताद्दधात्यावृत्यै। वायुमेवास्य परस्ताद्दधात्यावृत्यै। वायुमेवास्य परस्ताद्दधात्यावृत्यै। यथा वै हविषो गृहीतस्य स्कन्दति। यथा वै हविषो गृहीतस्य स्कन्दति। यथा वै हविषो गृहीतस्य स्कन्दति। एवं वा एतदश्वस्य स्कन्दति। एवं वा एतदश्वस्य स्कन्दति। एवं वा एतदश्वस्य स्कन्दति। यदस्योपाकृतस्य लोमानि क्षीयन्ते। यदस्योपाकृतस्य लोमानि क्षीयन्ते। यदस्योपाकृतस्य लोमानि क्षीयन्ते। यद्वालेषु काचानावयन्ति। यद्वालेषु काचानावयन्ति। यद्वालेषु काचानावयन्ति। लोमान्येवास्य तत्संभरन्ति। लोमान्येवास्य तत्संभरन्ति। लोमान्येवास्य तत्संभरन्ति। भूर्भुवः सुवरिति प्राजापत्याभिरावयन्ति। भूर्भुवः सुवरिति प्राजापत्याभिरावयन्ति। भूर्भुवः सुवरिति प्राजापत्याभिरावयन्ति। प्राजापत्यो वा अश्वः। प्राजापत्यो वा अश्वः। प्राजापत्यो वा अश्वः। स्वयैवैनं देवतया समर्थयन्ति। स्वयैवैनं देवतया समर्थयन्ति। भूरिति महिषी। भूरिति महिषी भूरिति महिषी। भुव इति वावाता आ। भुव इति वावाता आ भुव इति वावाता आ। सुवरिति परिवृत्ति। सुवरिति परिवृत्ति सुवरिति परिवृत्ति। एषां लोकानामभिजित्यै। एषां लोकानामभिजित्यै एषां लोकानामभिजित्यै। हिरण्यया आः काचा भवन्ति। हिरण्यया आः काचा भवन्ति हिरण्यया आः काचा भवन्ति। ज्योतिर्वै हिरण्यम्। ज्योतिर्वै हिरण्यं ज्योतिर्वै हिरण्यम्। राष्ट्रमश्वमेधः। राष्ट्रमश्वमेधः राष्ट्रमश्वमेधः। ज्योतिश्चैवास्मै राष्ट्रं च समीची दधाति। ज्योतिश्चैवास्मै राष्ट्रं च समीची दधाति ज्योतिश्चैवास्मै राष्ट्रं च समीची दधाति। सहस्रं भवन्ति। सहस्रं भवन्ति सहस्रं भवन्ति। सहस्रसंमितः सुवर्गो लोकः। सहस्रसंमितः सुवर्गो लोकः सहस्रसंमितः सुवर्गो लोकः। स्वर्गस्य लोकस्याभिजित्यै। स्वर्गस्य लोकस्याभिजित्यै स्वर्गस्य लोकस्याभिजित्यै। अपवा एतस्मात् तेज इन्द्रियं पशवश्रीः क्रामन्ति। अपवा एतस्मात् तेज इन्द्रियं पशवश्रीः क्रामन्ति। अपवा एतस्मात् तेज इन्द्रियं पशवश्रीः क्रामन्ति। यो अश्वमेधेन यजते। यो अश्वमेधेन यजते यो अश्वमेधेन यजते। वसवस्त्वां जन्तुगायत्रेण छन्दसेति महिष्यभ्यनक्ति। वसवस्त्वां जन्तुगायत्रेण छन्दसेति महिष्यभ्यनक्ति। वसवस्त्वां जन्तुगायत्रेण छन्दसेति महिष्यभ्यनक्ति। तेजो वा आज्यम्। तेजो वा आज्यम् तेजो वा आज्यम्। तेजो गायत्री। तेजो गायत्री तेजो गायत्री। तेजसैवास्मै तेजो वरुन्धे। तेजसैवास्मै तेजो वरुन्धे तेजसैवास्मै तेजो वरुन्धे। रुद्रास्त्वा आञ्जन्तु त्रैष्टुभेन छन्दसेति वावाता आ। रुद्रास्त्वा आञ्जन्तु त्रैष्टुभेन छन्दसेति वावाता आ। रुद्रास्त्वा आञ्जन्तु त्रैष्टुभेन छन्दसेति वावाता आ। तेजो वा आज्यम्। तेजो वा आज्यम् तेजो वा आज्यम्। इन्द्रियं त्रिष्टुप्। इन्द्रियं त्रिष्टुप् इन्द्रियं त्रिष्टुप्। तेजसैवास्मा इन्द्रियमवरुन्धे। तेजसैवास्मा इन्द्रियमवरुन्धे तेजसैवास्मा इन्द्रियमवरुन्धे। आदित्यास्त्वा आञ्जन्तु जागतेन छन्दसेति परिवृत्ति। आदित्यास्त्वा आञ्जन्तु जागतेन छन्दसेति परिवृत्ति। आदित्यास्त्वा आञ्जन्तु जागतेन छन्दसेति परिवृत्ति। तेजो वा आज्यम्। तेजो वा आज्यम् तेजो वा आज्यम्। पशवो जगति। पशवो जगति पशवो जगति। तेजसैवास्मै पशूनवरुन्धे। तेजसैवास्मै पशूनवरुन्धे तेजसैवास्मै पशूनवरुन्धे। पत्नयोऽभ्यञ्जन्ति। पत्नयोऽभ्यञ्जन्ति पत्नयोऽभ्यञ्जन्ति। श्रिया वा एतद्रूपम्। श्रिया वा एतद्रूपम् श्रिया वा एतद्रूपम्। यत्पत्नयः। यत्पत्नयः यत्पत्नयः। श्रियमेवास्मिन् तद्दधति। श्रियमेवास्मिन् तद्दधति श्रियमेवास्मिन् तद्दधति। नास्मात् तेज इन्द्रियं पशवः श्रीरपक्रामन्ति। नास्मात् तेज इन्द्रियं पशवः श्रीरपक्रामन्ति। नास्मात् तेज इन्द्रियं पशवः श्रीरपक्रामन्ति। लाजी छाचीन यशो मम इत्यतिरिक्तमन्नमश्वायोपाहरन्ति। लाजीन छाचीन यशो मम इत्यतिरिक्तमन्नमश्वायोपाहरन्ति। लाजीन छाचीन यशो मम इत्यतिरिक्तमन्नमश्वायोपाहरन्ति। प्रजामेवान्नादीं कुर्वते। ऋजामेवान्नादीं कुर्वते ऋजामेवान्नादीं कुर्वते। एतद्देवा अन्नमत्तैतदन्नमद्धि प्रजापत इत्याह। एतद्देवा अन्नमत्तैतदन्नमद्धि प्रजापत इत्याह। एतद्देवा अन्नमत्तैतदन्नमद्धि प्रजापत इत्याह। प्रजायामेवान्नाद्यं दधते। प्रजायामेवान्नाद्यं दधते। प्रजायामेवान्नाद्यं दधते। यदि नावजिघ्रेत्। यदि नावजिघ्रेत्। यदि नावजिघ्रेत्। अग्निः पशुरासीदित्यवघ्रापयेत्। अग्निः पशुरासीदित्यवघ्रापयेत्। अग्निः पशुरासीदित्यवघ्रापयेत्। अवहैव जिघ्रति। अवहैव जिघ्रति। अवहैव जिघ्रति। आक्रान् वाजीक्रमैत्यत्रिक्रमीद् वाजीद्यौस्ते पृष्ठं पृथिवी सधस्थमित्यश्वमनुमन्त्रयते। आक्रान् वाजीक्रमैरत्यक्रमीद् वाजीद्यौस्ते पृष्ठं पृथिवी सधस्थमित्यश्वमनुमन्त्रयते। आक्रान् वाजीक्रमैरत्यक्रमीद् वाजीद्यौस्ते पृष्ठं पृथिवी सधस्थमित्यश्वमनुमन्त्रयते। एषां लोकानामभिजित्यै। एषां लोकानामभिजित्यै। एषां लोकानामभिजित्यै। समिद्धो अञ्जन्कृदरं समिद्धो अञ्जन्कृदरं मतीनामित्यश्वस्या प्रियो भवन्ति सरूपत्वाय। समिद्धो अञ्जन्कृदरं मतीनामित्यश्वस्या प्रियो भवन्ति सरूपत्वाय। समिद्धो अञ्जन्कृदरं मतीनामित्यश्वस्या प्रियो भवन्ति सरूपत्वाय। परितस्थुष इत्याहे मे एवास्मै युनक्त्यभिजित्यै भरन्त्यश्वमेधोरुन्धे रूपं जिघ्रति त्रीणि च। परितस्थुष इत्याहे मे एवास्मै युनक्त्यभिजित्यै भरन्त्यश्वमेधोरुन्धे रूपं जिघ्रति त्रीणि च। परितस्थुष इत्याहे मे एवास्मै युनक्त्यभिजित्यै भरन्त्यश्वमेधोरुन्धे रूपं जिघ्रति त्रीणि च। तेजसा वा एष ब्रह्मवर्चसेन व्यृध्यते। तेजसा वा एष ब्रह्मवर्चसेन व्यृध्यते। तेजसा वा एष ब्रह्मवर्चसेन व्यृध्यते। योऽश्वमेधेन यजते। योऽश्वमेधेन यजते। योऽश्वमेधेन यजते। होता च ब्रह्मा च ब्रह्मौद्यं वदतः। होता च ब्रह्मा च ब्रह्मोद्यं वदतः। होता च ब्रह्मा च ब्रह्मोद्यं वदतः। तेजसा चैवैनं ब्रह्मवर्चसेन च समर्धयतः। तेजसा चैवैनं ब्रह्मवर्चसेन च समर्धयतः। तेजसा चैवैनं ब्रह्मवर्चसेन च समर्धयतः। दक्षिणतो ब्रह्मा भवति। दक्षिणतो ब्रह्मा भवति। दक्षिणतो ब्रह्मा भवति। दक्षिणत आयतनो वै ब्रह्मा। दक्षिणत आयतनो वै ब्रह्मा। दक्षिणत आयतनो वै ब्रह्मा। बार्हस्पत्यो वै ब्रह्मा। बार्हस्पत्यो वै ब्रह्मा। बार्हस्पत्यो वै ब्रह्मा। ब्रह्मवर्चसमेवास्य दक्षिणतो दधाति। ब्रह्मवर्चसमेवास्य दक्षिणतो दधाति। ब्रह्मवर्चसमेवास्य दक्षिणतो दधाति। तस्माद्दक्षिणोऽर्धो ब्रह्मवर्चसितरः। तस्माद्दक्षिणोऽर्धो ब्रह्मवर्चसितरः। तस्माद्दक्षिणोऽर्धो ब्रह्मवर्चसितरः। उत्तरतो होता भवति। उत्तरतो होता भवति। उत्तरतो होता भवति। उत्तरत आयतनो वै होता। उत्तरत आयतनो वै होता। उत्तरत आयतनो वै होता। हरिः ओम्।